सुगोमय सुनन्दयावनुहस्तकम् अनङ्गरङ्गसागर नमामि कृष्णनागर नमामि कृष्णनागर नमामि कृष्णनागर नमामि कृष्णनागर नमामि कृष्णनागर। गुरजगर्भलोचन विशाललोललोचन विद्युतकोपमोचन नमामि पद्मलोचन नमामि पद्मलोचन नमामि पद्मलोचन नमामि पद्मलोचन नमामि पद्मलोचन। करारविन्दभूधरं स्वतावलोकसुन्दरं महेन्द्रमानकारणं नमामि कृष्णवारणं नमामि कृष्णवारणं नमामि कृष्णवारणं नमामि कृष्णवारणं नमामि कृष्णवारणं। कदम्बशैलकुण्डलं सुचारुकण्ठमण्डलं प्रजात्मैकवल्लभं नमामि कृष्णदुर्लभं नमामि कृष्णदुर्लभं नमामि कृष्णदुर्लभं नमामि कृष्णदुर्लभं नमामि कृष्णदुर्लभं। यशोदय सुमोदय सुगोमय सनन्दय कृतेव सुखदायकं नमामि गोपनायकं नमामि गोपनायकं नमामि गोपनायकं नमामि गोपनायकं नमामि गोपनायकं। सदैव पादपङ्कजं मदीयमानसे निजं दधानमृतबालकं नमामि नन्दबालकं नमामि नन्दबालकं नमामि नन्दबालकं नमामि नन्दबालकं नमामि नन्दबालकं। समस्तदोषशोषणं समस्तलोकपोषणं समस्तगोपमानसं नमामि नन्दलालसं नमामि नन्दलालसं नमामि नन्दलालसं नमामि नन्दलालसं नमामि नन्दलालसं। घोरभरवतारकं भवन्ति कर्णधारकं यशोमती किशोरकं नमामि चितचोरकं नमामि चितचोरकं नमामि चितचोरकं। दुगन्धकान्तभङ्गिनं सदा सदालसङ्गिनं दिने दिने नमः नमः नमामि नन्दसङ्गमं नमामि नन्दसङ्गमं नमामि नन्दसङ्गमं नमामि नन्दसङ्गमं नमामि नन्दसङ्गमं। गुणाकरं सुखाकरं कृपापरं कृपावरं सुरतिसिद्धकन्दमं नमामि गोपनन्दनं नमामि गोपनन्दनं नमामि गोपनन्दनं नमामि गोपनन्दनं नमामि गोपनन्दनं। नवीन गोपनगरं नवीन केलिलम्पटं नमामि मेघसुन्दरं तडितप्रल्लसङ्गमं तडितपल्लसङ्गमं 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 तडितपल्लसङ्गमं। हरिः ओम्। ओम नारो ब्रह्मस्वरूपं विबुधगणयुतं भक्तस्य नन्दकन्द रम्यकारनिमीश सकलगुणयुतं पद्मनाभ मनीषा विश्वाधीश मुकुन्द सरसिजतनय भीमपूर्णा स्वरूपा वन्दे देवेन्द्र वन्द्य कलिकलुषहरा श्री जगन्नाथ देवो श्री जगन्नाथ देवो।